गरलं तरलानलं पुरस्ताद् जलदेहे उद्विजगाळकाळकूटम् अमरस्तुति वादमोदनिघ्नः गिरिशः तद् निपपौ भवत्प्रियार्थम् गरलं तरलानलं पुरस्ताद् जलदेरुद्विजगाळकाळकूटम् अमरस्तुतिवादमोदनिघ्नो गिरिशस्तत्निबभौ भवत्प्रियार्थम् विमदल्सु सुरा असुरेषु जाता सुरभिः तां गृषिषु न्यताः त्रिधामन् हयरत्नम् अभूद् अद इबरत्नं द्युदरुः च अप्सरसः सुरेषु तानि विमदल्सु सुरासुरेषु जाता सुरभिस्तां ऋषिषु न्यतास्त्रिधामन् हयरत्नमभूददोभरत्नं द्युदरुश्चाप्सरससुरेषु तानि जगदीशा भवल्परा तदानीं कमनीया कमला बभूव देवी अमलाम् अवलोक्ययां विलोलः सकलः अपि स्पृहयां बभूव लोकः जगदीशा भवत्परा तदानीं कमनीया कमला बभूव देवी अमलाम् अवलोक्ययां विलोला सकलोऽपि स्पृहयां बभूव लोका त्वयि दत्तहृदे तदा एव देव्यै त्रिदशेन्द्रः मणिपीडिकां व्यधारयत् सकलोपहृता सकल उपहृता अभिषेचनीयैः ऋषयः तां श्रुतिगीर्भिः अभ्यषिञ्चन् त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीडिकां व्यधारयत् सकलोपहृदाभिषेचनीयैर्षयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेक जलानुपादिमुग्धा त्वद् अभाङ्गैः अवभूषित अङ्गवल्लीं मणिकुण्डल पीतचेलहार प्रमुखैः ताम् अमरादयः अन्वभूषन् अभिषेकजलानुपादिमुग्ध त्वदभाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्तामरादयोन्वभूषन् वरणस्रजम् आत्तभृङ्गनादां ददति सा कुजकुम्भमन्तयाना पदश्चिञ्जित मञ्जुनूपुरा त्वं कलितव्रीलविलासम् आससाद वरणस्रजमात्तभृङ्गनादां ददति सा कुजकुम्भमन्तयाना पदचिञ्जितमञ्जुनूपुरा त्वां कलितव्रीलविलासमाससाद गिरिश द्रुहिणादि सर्वदेवान् गुणभाजः अविमुक्तदोषलेशान् अवमृश्य सदा एव सर्वरम्ये निहिता त्वयि अनया अपि दिव्यमाला गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानिद एनां
भुवनानां जननीम् अनन्यभावां त्वद् उरो विलसद् तदीक्षण श्रीपरिवृष्ट्या परिपुष्टम् आस विश्वम् उरसा तरसा ममानिदैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसत्तदीक्षण श्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अधिमोहनविभ्रमा तदानीं मदयन्ती गलु वारुणी निरागाद् तमसः पदवीम् अदाह त्वम् एताम् अधिसम्माननया महासुरेभ्यः अधिमोहनविभ्रमा तदानीं मदयन्ती गलु वारुणी निरागाद् तमस पदवीमदास्त्वमेनामधिसम्माननया महासुरेभ्यः तरुणाम्बुद सुन्दरः तदा त्वं ननु धन्वन्तरिः उत्थितः अम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुदालयेश अखिलम् आर्तिं हर मारुदालयेश तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशे अमृतं कलशे वहन् कराभ्यामखिलार्तिं हर मारुदालयेश।